पार्वती प्रियपुत्राय पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ गजराजास्य कर्तव्यं लोकपालनम्। उत्तिष्ठोत्तिष्ठ विघ्नेश उत्तिष्ठ गणनायका। उत्तिष्ठ गिरिजापुत्रा जगतां मङ्गलं कुरु। श्रीकाणिपाकवरसिद्धिविनायकत्वं प्रीत्याद्य जागृहि कुरु प्रियमङ्गलानि। त्रैलोक्यरक्षणकराणि महोज्ज्वलानि। श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीमद्विहारपुरवास शिवात्मजाता कूपोद्भवाद्भुतविलास स्वयम्भुमूर्ते। श्रीदेवशङ्खलिखिताश्रितपादपद्मा श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीनारिकेळवनशोभितपुष्टिगात्रा क्षीराभिषिक्तशुभविग्रहतत्त्वमूर्ते। दिव्याङ्गमूषिकसुवाहनमोदरूपा श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीकाणिपाकवरभूतलवासतुष्ट हे आदिपूज्य अरुणारुणभानुतेज। प्राचीदिशाम्बरमिदं रविकान्तिनिष्ठं श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीबाहुदा शुभतरङ्गसुबाहुदत्त सुस्निग्धशीतलकणानपि सङ्गृहीत्य प्राभातवायुरिहयास्यति सेवनाय श्रीमद्विनायक विभो तव सुप्रभातम्। गौरीकराम्बुजसुलालितदिव्यवक्त्र श्रीकण्ठमानसमुदाकरमोदरूप कैलासशैलशिखरस्थितबालभानो श्रीमद्गणेश्वर विभो तव सुप्रभातम्। दूर्वाङ्कुराणि जलजानि सुपुष्पकाणि बिल्वानि पूजनविधौ च सुसज्जितानि। नित्यार्चनोत्सुकमदोत्कटवारणास्य श्रीमद्गणेश्वर विभो तव सुप्रभातम्। हृत्कूपमध्यसमुपस्थितचित्स्वरूप कूटस्थतत्त्वमिदमेव हि बोधनेन त्वामत्र भासि विदधासि समस्तशोभान् श्रीमद्गणेश्वर विभो तव सुप्रभातम्। श्रीमुद्गलाख्यमुनिसन्नुत सच्चरित्र वासिष्ठगृत्समदमुख्यऋषीश्वरीट्या वेदोक्तदेवगणमन्त्रगणादिनाथ श्रीमद्गणेश्वर विभो तव सुप्रभातम्। ऋग्वेदकीर्तितगणाधिपज्येष्ठराजा त्वं ब्रह्मणस्पतिरिति प्रकटीकृतोऽसि। आधर्वशीर्षमनुमन्त्रितदिव्यमूर्ते श्रीमद्गणेश्वर विभो तव सुप्रभातम्। ब्रह्मादिदेव परिकीर्तितवेदपाठाः त्वच्छूर्पकर्णकुहरौ प्रविशन्ति देवाः। श्रुत्याधुनैव परिपालय धर्मसङ्घान् श्रीवल्लभेश भगवन् तव सुप्रभातम्। हेरम्बलम्बजठराद्भुतदिव्यगात्रा प्रारम्भपूजनमिदं दयया गृहीत्वा सर्वाशुभानि परिनाशय सर्वपुत्र श्रीवल्लभेश भगवन् तव सुप्रभातम्। भानुदयेन न हि दृश्यति चन्द्रबिम्बं त्वत्फालदेशशशिरेव विभाति नित्यं। सत्यस्वरूपनिगमागमसन्नुताङ्घ्रे श्रीवल्लभेश भगवन् तव सुप्रभातम्। कालाग्निरुद्रसुतकालनियामकत्वं कालानुकूलफलदोऽसि कलामयोऽसि कल्याणकारककलाधरशेखरोऽसि श्रीवल्लभेश भगवन् तव सुप्रभातम्। उग्रस्वरूपरिपुनाशक उग्रपुत्र सौम्योऽसि सोमविनुतोऽसि प्रशान्तरूप सर्वेश सर्वफलकारक सर्वमूर्ते श्रीवल्लभेश भगवन् तव सुप्रभातम्। दारिद्र्यदुःखभयभञ्जन दक्ष स्वामिन् तारुण्यविग्रहधनादिफलप्रदायिन् लावण्यमञ्जुलकलान्वितरञ्जितास्य हे विघ्ननाथ भगवन् तव सुप्रभातम्। गम्भीजतुष्टगणराजगकारपूज्य गान्धर्वगानपरिवर्तितनादमूर्ते गाङ्गेयगण्यगणिताधिककलास्वरूप श्रीमद्विनायक विभो तव सुप्रभातम्। मूलादिचक्रनिलयोच्युतयोगमूर्ते त्वामादिदेवमनुचिन्त्य तरन्ति भक्ताः। रागादिदोषपरिहारक वेदवेद्या हे विघ्ननाथ भगवन् तव सुप्रभातम्। लक्ष्म्यादिशक्तियुतशक्ति गणेश्वरोऽसि दिव्याक्षरोऽसि शुभमन्त्रविराजितोऽसि तन्त्रादिभिर्नुतनतेष्टतवल्लभेश हे विघ्ननाथ भगवन् तव सुप्रभातम्। नागोपवीतधरनाथ विनोदचित्त नागास्य नाशित महाघनतानुरक्त आनन्दतुन्दिलतनो बहिरान्तरस्थ हे विघ्ननाथ भगवन् तव सुप्रभातम्। भद्रे भवक्त्र नवभद्रदभद्रतेज रुद्रप्रियात्मज मदद्रवशक्तियुक्त आद्रीशजा मधुरवत्सलतानिधान हे विघ्ननाथ भगवन् तव सुप्रभातम्। सर्वार्थसिद्धिफलदायक बुद्धिदायिन् विघ्नाद्रिवज्रपरिपूज्य चतुर्थिकाले भद्रं पदं दिशसि भक्तगणार्थितोऽसि हे विघ्ननाथ भगवन् तव सुप्रभातम्। बालादिभव्य बहुरूपधरोऽसि देव चिन्तामणिस्त्वमसि सर्वफलप्रदोऽसि त्वन्नाम दिव्यमणिरस्ति जगद्धिताय हे विघ्ननाथ भगवन् तव सुप्रभातम्। पार्वती प्रियपुत्राय पूर्वा सन्ध्या प्रवर्तते उत्तिष्ठ गजराजास्य कर्तव्यं लोकपालनम्। उत्तिष्ठोत्तिष्ठ विघ्नेश उत्तिष्ठ गणनायका उत्तिष्ठ गिरिजापुत्रा जगतां मङ्गलं कुरु। श्रीकाणिपाकवरसिद्धिविनायकत्वं प्रीत्याद्य जागृहि कुरु प्रियमङ्गलानि त्रैलोक्यरक्षणकराणि महोज्ज्वलानि श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीमद्विहारपुरवास शिवात्मजाता कूपोद्भवाद्भुतविलास स्वयम्भुमूर्ते श्रीदेवशङ्खलिखिताश्रितपादपद्मा श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीनारिकेळवनशोभितपुष्टिगात्रा क्षीराभिषिक्तशुभविग्रहतत्त्वमूर्ते दिव्याङ्गमूषिकसुवाहनमोदरूपा श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीकाणिपाकवरभूतलवासतुष्ट हे आदिपूज्य अरुणारुणभानुतेज प्राचीदिशाम्बरमिदं रविकान्तिनिष्ठं श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीबाहुदा शुभतरङ्गसुबाहुदत्त सुस्निग्धशीतलकणानपि सङ्गृहीत्य प्राभातवायुरिहयास्यति सेवनाय श्रीमद्विनायक विभो तव सुप्रभातम्। गौरीकराम्बुजसुलालितदिव्यवक्त्र श्रीकण्ठमानसमुदाकरमोदरूप कैलासशैलशिखरस्थितबालभानो श्रीमद्गणेश्वर विभो तव सुप्रभातम्। दूर्वाङ्कुराणि जलजानि सुपुष्पकाणि बिल्वानि पूजनविधौ च सुसज्जितानि नित्यार्चनोत्सुकमदोत्कटवारणास्य श्रीमद्गणेश्वर विभो तव सुप्रभातम्। हृत्कूपमध्यसमुपस्थितचित्स्वरूपा कूटस्थतत्त्वमिदमेव हि बोधनेन त्वामत्र भासि विदधासि समस्तशोभान् श्रीमद्गणेश्वर विभो तव सुप्रभातम्। श्रीमुद्गलाख्यमुनिसन्नुत सच्चरित्र वासिष्ठगृत्समदमुख्य ऋषीश्वरीट्या वेदोक्तदेवगणमन्त्रगणादिनाथ श्रीमद्गणेश्वर विभो तव सुप्रभातम्। ऋग्वेदकीर्तितगणाधिपज्येष्ठराजा त्वं ब्रह्मणस्पतिरिति प्रकटीकृतोऽसि आधर्वशीर्षमनुमन्त्रितदिव्यमूर्ते श्रीमद्गणेश्वर विभो तव सुप्रभातम्। ब्रह्मादिदेव परिकीर्तितवेदपाठाः त्वच्छूर्पकर्णकुहरौ प्रविशन्ति देवाः श्रुत्याधुनैव परिपालय धर्मसङ्घान् श्रीवल्लभेश भगवन् तव सुप्रभातम्। हेरम्बलम्बजठराद्भुतदिव्यगात्रा प्रारम्भपूजनमिदं दयया गृहीत्वा सर्वाशुभानि परिनाशय सर्वपुत्र। श्रीवल्लभेश भगवन् तव सुप्रभातम्। भानुदयेन नहि दृश्यति चन्द्रबिम्बं त्वत्फालदेश शशिरेव विभाति नित्यं। सत्यस्वरूपनिगमागमसन्नुताङ्घ्रे श्रीवल्लभेश भगवन् तव सुप्रभातम्। कालाग्निरुद्रसुतकालनियामकत्वं कालानुकूलफलदोऽसि कलामयोऽसि। कल्याणकारककलाधरशेखरोऽसि श्रीवल्लभेश भगवन् तव सुप्रभातम्। उग्रस्वरूपरिपुनाशक उग्रपुत्र सौम्योऽसि सोमविनुतोऽसि प्रशान्तरूप। सर्वेश सर्वफलकारक सर्वमूर्ते श्रीवल्लभेश भगवन् तव सुप्रभातम्। दारिद्र्यदुःखभयभञ्जन दक्ष स्वामिन् तारुण्यविग्रहधनादिफलप्रदायिन्। लावण्यमञ्जुलकलान्वितरञ्जितास्य हे विघ्ननाथ भगवन् तव सुप्रभातम्। गम्भीजतुष्टगणराजगकारपूज्य गान्धर्वगानपरिवर्तितनादमूर्ते। गाङ्गेयगण्यगणिताधिककलास्वरूप श्रीमद्विनायक विभो तव सुप्रभातम्। मूलादिचक्रनिलयोच्युतयोगमूर्ते त्वामादिदेवमनुचिन्त्य तरन्ति भक्ताः। रागादिदोषपरिहारकवेदवेद्या हे विघ्ननाथ भगवन् तव सुप्रभातम्। लक्ष्म्यादिशक्तियुतशक्तिगणेश्वरोऽसि दिव्याक्षरोऽसि शुभमन्त्रविराजितोऽसि। तन्त्रादिभिर्नुतनतेष्टतवल्लभेश हे विघ्ननाथ भगवन् तव सुप्रभातम्। नागोपवीतधरनाथ विनोदचित्त नागास्य नाशित महाघनतानुरक्त। आनन्दतुन्दिलतनो बहिरान्तरस्थ हे विघ्ननाथ भगवन् तव सुप्रभातम्। भद्रे भवक्त्र नवभद्रदभद्रतेज रुद्रप्रियात्मज मदद्रवशक्तियुक्त। आद्रीशजा मधुरवत्सलतानिधान हे विघ्ननाथ भगवन् तव सुप्रभातम्। सर्वार्थसिद्धिफलदायक बुद्धिदायिन् विघ्नात्रिवज्रपरिपूज्य चतुर्थिकाले। भद्रं पदं दिशसि भक्तगणार्थितोऽसि हे विघ्ननाथ भगवन् तव सुप्रभातम्। बालादिभव्य बहुरूपधरोऽसि देव चिन्तामणिस्त्वमसि सर्वफलप्रदोऽसि। त्वन्नाम दिव्यमणिरस्ति जगद्धिताय हे विघ्ननाथ भगवन् तव सुप्रभातम्। पार्वती प्रियपुत्राय पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ गजराजास्य कर्तव्यं लोकपालनम्। उत्तिष्ठोत्तिष्ठ विघ्नेश उत्तिष्ठ गणनायका। उत्तिष्ठ गिरिजापुत्रा जगतां मङ्गलं कुरु। श्रीकाणिपाकवरसिद्धिविनायकत्वं प्रीत्याद्य जागृहि कुरु प्रियमङ्गलानि। त्रैलोक्यरक्षणकराणि महोज्ज्वलानि श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीमद्विहारपुरवास शिवात्मजाता कूपोद्भवाद्भुतविलास स्वयम्भुमूर्ते। श्रीदेवशङ्खलिखिताश्रितपादपद्मा श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीनारिकेळवनशोभितपुष्टिगात्रा क्षीराभिषिक्तशुभविग्रहतत्त्वमूर्ते। दिव्याङ्गमूषिकसुवाहनमोदरूपा श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीकाणिपाकवरभूतलवासतुष्ट हे आदिपूज्य अरुणारुणभानुतेज। प्राचीदिशाम्बरमिदं रविकान्तिनिष्ठं श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीबाहुदा शुभतरङ्गसुबाहुदत्त सुस्निग्धशीतलकणानपि सङ्गृहीत्य प्राभातवायुरिहयास्यति सेवनाय श्रीमद्विनायक विभो तव सुप्रभातम्। गौरीकराम्बुजसुलालितदिव्यवक्त्र श्रीकण्ठमानसमुदाकरमोदरूप। कैलासशैलशिखरस्थितबालभानो श्रीमद्गणेश्वर विभो तव सुप्रभातम्। दूर्वाङ्कुराणि जलजानि सुपुष्पकाणि बिल्वानि पूजनविधौ च सुसज्जितानि नित्यार्चनोत्सुकमदोत्कटवारणास्य श्रीमद्गणेश्वर विभो तव सुप्रभातम्। हृत्कूपमध्यसमुपस्थितचित्स्वरूप कूटस्थतत्त्वमिदमेव हि बोधनेन त्वामत्र भासि विदधासि समस्तशोभान् श्रीमद्गणेश्वर विभो तव सुप्रभातम्। श्रीमुद्गलाख्यमुनिसन्नुत सच्चरित्र वासिष्ठगृत्समदमुख्य ऋषीश्वरीट्या वेदोक्तदेवगणमन्त्रगणादिनाथ श्रीमद्गणेश्वर विभो तव सुप्रभातम्। ऋग्वेदकीर्तितगणाधिपज्येष्ठराज त्वं ब्रह्मणस्पतिरिति प्रकटीकृतोऽसि आधर्वशीर्षमनुमन्त्रितदिव्यमूर्ते श्रीमद्गणेश्वर विभो तव सुप्रभातम्। ब्रह्मादिदेव परिकीर्तितवेदपाठाः त्वच्छूर्पकर्णकुहरौ प्रविशन्ति देवाः श्रुत्याधुनैव परिपालय धर्मसङ्घान् श्रीवल्लभेश भगवन् तव सुप्रभातम्। हेरम्बलम्बजठराद्भुतदिव्यगात्रा प्रारम्भपूजनमिदं दयया गृहीत्वा सर्वाशुभानि परिनाशय सर्वपुत्र श्रीवल्लभेश भगवन् तव सुप्रभातम्। भानुदयेन न हि दृश्यति चन्द्रबिम्बं त्वत्फालदेशशशिरेव विभाति नित्यं सत्यस्वरूपनिगमागमसन्नुताङ्घ्रे श्रीवल्लभेश भगवन् तव सुप्रभातम्। कालाग्निरुद्रसुतकालनियामकत्वं कालानुकूलफलदोऽसि कलामयोऽसि कल्याणकारककलाधरशेखरोऽसि श्रीवल्लभेश भगवन् तव सुप्रभातम्। उग्रस्वरूपरिपुनाशक उग्रपुत्र सौम्योऽसि सोमविनुतोऽसि प्रशान्तरूप सर्वेश सर्वफलकारक सर्वमूर्ते श्रीवल्लभेश भगवन् तव सुप्रभातम्। दारिद्र्यदुःखभयभञ्जनदक्षस्वामिन् तारुण्यविग्रहधनादिफलप्रदायिन् लावण्यमञ्जुलकलान्वितरञ्जितास्य हे विघ्ननाथ भगवन् तव सुप्रभातम्। गम्भीजतुष्टगणराजगकारपूज्य गान्धर्वगानपरिवर्तितनादमूर्ते गाङ्गेयगण्यगणिताधिककलास्वरूप श्रीमद्विनायक विभो तव सुप्रभातम्। मूलादिचक्रनिलयोच्युतयोगमूर्ते त्वामादिदेवमनुचिन्त्य तरन्ति भक्ताः रागादिदोषपरिहारकवेदवेद्या हे विघ्ननाथ भगवन् तव सुप्रभातम्। लक्ष्म्यादिशक्तियुतशक्तिगणेश्वरोऽसि दिव्याक्षरोऽसि शुभमन्त्रविराजितोऽसि तन्त्रादिभिर्नुतनतेष्टतवल्लभेश हे विघ्ननाथ भगवन् तव सुप्रभातम्। नागोपवीतधरनाथ विनोदचित्त नागास्य नाशितमहाघनतानुरक्त आनन्दतुन्दिलतनो बहिरान्तरस्थ हे विघ्ननाथ भगवन् तव सुप्रभातम्। भद्रे भवक्त्र नवभद्रदभद्रतेज रुद्रप्रियात्मज मदद्रवशक्तियुक्त आद्रीशजा मधुरवत्सलतानिधान हे विघ्ननाथ भगवन् तव सुप्रभातम्। सर्वार्थसिद्धिफलदायक बुद्धिदायिन् विघ्नात्रिवज्रपरिपूज्य चतुर्थिकाले भद्रं पदं दिशसि भक्तगणार्थितोऽसि हे विघ्ननाथ भगवन् तव सुप्रभातम्। बालादिभव्य बहुरूपधरोऽसि देव चिन्तामणिस्त्वमसि सर्वफलप्रदोऽसि त्वन्नाम दिव्यमणिरस्ति जगद्धिताय हे विघ्ननाथ भगवन् तव सुप्रभातम्। पार्वती प्रियपुत्राय पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ गजराजास्य कर्तव्यं लोकपालनम्। उत्तिष्ठोत्तिष्ठ विघ्नेश उत्तिष्ठ गणनायका। उत्तिष्ठ गिरिजापुत्रा जगतां मङ्गलं कुरु। श्रीकाणिपाकवरसिद्धिविनायकत्वं प्रीत्याद्य जागृहि कुरु प्रियमङ्गलानि। त्रैलोक्यरक्षणकराणि महोज्ज्वलानि श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीमद्विहारपुरवास शिवात्मजाता कूपोद्भवाद्भुतविलास स्वयम्भुमूर्ते। श्रीदेवशङ्खलिखिताश्रितपादपद्मा श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीनारिकेळवनशोभितपुष्टिगात्रा क्षीराभिषिक्तशुभविग्रहतत्त्वमूर्ते। दिव्याङ्गमूषिकसुवाहनमोदरूपा श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीकाणिपाकवरभूतलवासतुष्ट हे आदिपूज्य अरुणारुणभानुतेज। प्राचीदिशाम्बरमिदं रविकान्तिनिष्ठं श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीबाहुदा शुभतरङ्गसुबाहुदत्त सुस्निग्धशीतलकणानपि सङ्गृहीत्य प्राभातवायुरिहयास्यति सेवनाय श्रीमद्विनायक विभो तव सुप्रभातम्। गौरीकराम्बुजसुलालितदिव्यवक्त्र श्रीकण्ठमानसमुदाकरमोदरूप कैलासशैलशिखरस्थितबालभानो श्रीमद्गणेश्वर विभो तव सुप्रभातम्। दूर्वाङ्कुराणि जलजानि सुपुष्पकाणि बिल्वानि पूजनविधौ च सुसज्जितानि नित्यार्चनोत्सुकमदोत्कटवारणास्य श्रीमद्गणेश्वर विभो तव सुप्रभातम्। हृत्कूपमध्यसमुपस्थितचित्स्वरूपा कूटस्थतत्त्वमिदमेव हि बोधनेन त्वामत्र भासि विदधासि समस्तशोभान् श्रीमद्गणेश्वर विभो तव सुप्रभातम्। श्रीमुद्गलाख्यमुनिसन्नुत सच्चरित्र वासिष्ठगृत्समदमुख्य ऋषीश्वरीट्या वेदोक्तदेवगणमन्त्रगणादिनाथ श्रीमद्गणेश्वर विभो तव सुप्रभातम्। ऋग्वेदकीर्तितगणाधिपज्येष्ठराजा त्वं ब्रह्मणस्पतिरिति प्रकटीकृतोऽसि आधर्वशीर्षमनुमन्त्रितदिव्यमूर्ते श्रीमद्गणेश्वर विभो तव सुप्रभातम्। ब्रह्मादिदेव परिकीर्तितवेदपाठाः त्वच्छूर्पकर्णकुहरौ प्रविशन्ति देवाः श्रुत्याधुनैव परिपालय धर्मसङ्घान् श्रीवल्लभेश भगवन् तव सुप्रभातम्। हेरम्बलम्बजठराद्भुतदिव्यगात्रा प्रारम्भपूजनमिदं दयया गृहीत्वा सर्वाशुभानि परिनाशय सर्वपुत्रा श्रीवल्लभेश भगवन् तव सुप्रभातम्। भानुदयेन न हि दृश्यति चन्द्रबिम्बं त्वत्फालदेशशशिरेव विभाति नित्यं सत्यस्वरूपनिगमागमसन्नुताङ्घ्रे श्रीवल्लभेश भगवन् तव सुप्रभातम्। कालाग्निरुद्रसुतकालनियामकत्वं कालानुकूलफलदोऽसि कलामयोऽसि कल्याणकारककलाधरशेखरोऽसि श्रीवल्लभेश भगवन् तव सुप्रभातम्। उग्रस्वरूपरिपुनाशक उग्रपुत्र सौम्योऽसि सोमविनुतोऽसि प्रशान्तरूपा सर्वेश सर्वफलकारक सर्वमूर्ते श्रीवल्लभेश भगवन् तव सुप्रभातम्। दारिद्र्यदुःखभयभञ्जन दक्ष स्वामिन् तारुण्यविग्रहधनादिफलप्रदायिन् लावण्यमञ्जुलकलान्वितरञ्जितास्य हे विघ्ननाथ भगवन् तव सुप्रभातम्। गम्भीजतुष्टगणराजगकारपूज्य गान्धर्वगानपरिवर्तितनादमूर्ते गाङ्गेयगण्यगणिताधिककलास्वरूप श्रीमद्विनायक विभो तव सुप्रभातम्। मूलादिचक्रनिलयोच्युतयोगमूर्ते त्वामादिदेवमनुचिन्त्य तरन्ति भक्ताः रागादिदोषपरिहारकवेदवेद्या हे विघ्ननाथ भगवन् तव सुप्रभातम्। लक्ष्म्यादिशक्तियुतशक्तिगणाधिनाथ। गणेश्वरोऽसि दिव्याक्षरोऽसि शुभमन्त्रविराजितोऽसि तन्त्रादिभिर्नुतनतेष्टतवल्लभेश हे विघ्ननाथ भगवन् तव सुप्रभातम्। नागोपवीतधरनाथ विनोदचित्त नागास्य नाशित महाघनतानुरक्त आनन्दतुन्दिलतनो बहिरान्तरस्थ हे विघ्ननाथ भगवन् तव सुप्रभातम्। भद्रे भवक्त्र नवभद्रदभद्रतेज रुद्रप्रियात्मज मदद्रवशक्तियुक्त आद्रीशजा मधुरवत्सलतानिधान हे विघ्ननाथ भगवन् तव सुप्रभातम्। सर्वार्थसिद्धिफलदायक बुद्धिदायिन् विघ्नात्रिवज्रपरिपूज्य चतुर्थिकाले भद्रं पदं दिशसि भक्तगणार्थितोऽसि हे विघ्ननाथ भगवन् तव सुप्रभातम्। बालादिभव्य बहुरूपधरोऽसि देव चिन्तामणिस्त्वमसि सर्वफलप्रदोऽसि त्वन्नाम दिव्यमणिरस्ति जगद्धिताय हे विघ्ननाथ भगवन् तव सुप्रभातम्। पार्वती प्रियपुत्राय पूर्वा सन्ध्या प्रवर्तते उत्तिष्ठ गजराजास्य कर्तव्यं लोकपालनम्। उत्तिष्ठोत्तिष्ठ विघ्नेश उत्तिष्ठ गणनायका उत्तिष्ठ गिरिजापुत्रा जगतां मङ्गलं कुरु। श्रीकाणिपाकवरसिद्धिविनायकत्वं प्रीत्याद्य जागृहि कुरु प्रियमङ्गलानि त्रैलोक्यरक्षणकराणि महोज्ज्वलानि श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीमद्विहारपुरवास शिवात्मजाता कूपोद्भवाद्भुतविलास स्वयम्भुमूर्ते श्रीदेवशङ्खलिखिताश्रितपादपद्मा श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीनारिकेळवनशोभितपुष्टिगात्रा क्षीराभिषिक्तशुभविग्रहतत्त्वमूर्ते दिव्याङ्गमूषिकसुवाहनमोदरूपा श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीकाणिपाकवरभूतलवासतुष्ट हे आदिपूज्य अरुणारुणभानुतेज प्राचीदिशाम्बरमिदं रविकान्तिनिष्ठं श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीबाहुदा शुभतरङ्गसुबाहुदत्त सुस्निग्धशीतलकणानपि सङ्गृहीत्य प्राभातवायुरिहयास्यति सेवनाय श्रीमद्विनायक विभो तव सुप्रभातम्। गौरीकराम्बुजसुलालितदिव्यवक्त्र श्रीकण्ठमानसमुदाकरमोदरूप कैलासशैलशिखरस्थितबालभानो श्रीमद्गणेश्वर विभो तव सुप्रभातम्। दूर्वाङ्कुराणि जलजानि सुपुष्पकाणि बिल्वानि पूजनविधौ च सुसज्जितानि नित्यार्चनोत्सुकमदोत्कटवारणास्य श्रीमद्गणेश्वर विभो तव सुप्रभातम्। हृत्कूपमध्यसमुपस्थितचित्स्वरूप कूटस्थतत्त्वमिदमेव हि बोधनेन त्वामत्र भासि विदधासि समस्तशोभान् श्रीमद्गणेश्वर विभो तव सुप्रभातम्। श्रीमुद्गलाख्यमुनिसन्नुत सच्चरित्र वासिष्ठगृत्समदमुख्य ऋषीश्वरीट्या वेदोक्तदेवगणमन्त्रगणादिनाथ श्रीमद्गणेश्वर विभो तव सुप्रभातम्। ऋग्वेदकीर्तितगणाधिपज्येष्ठराजा त्वं ब्रह्मणस्पतिरिति प्रकटीकृतोऽसि आधर्वशीर्षमनुमन्त्रितदिव्यमूर्ते श्रीमद्गणेश्वर विभो तव सुप्रभातम्। ब्रह्मादिदेव परिकीर्तितवेदपाठाः त्वच्छूर्पकर्णकुहरौ प्रविशन्ति देवाः श्रुत्याधुनैव परिपालय धर्मसङ्घान् श्रीवल्लभेश भगवन् तव सुप्रभातम्। हेरम्बलम्बजठराद्भुतदिव्यगात्रा प्रारम्भपूजनमिदं दयया गृहीत्वा सर्वाशुभानि परिनाशय सर्वपुत्र। श्रीवल्लभेश भगवन् तव सुप्रभातम्। भानुदयेन न हि दृश्यति चन्द्रबिम्बं त्वत्फालदेश शशिरेव विभाति नित्यं। सत्यस्वरूप निगमागमसन्नुताङ्घ्रे श्रीवल्लभेश भगवन् तव सुप्रभातम्। कालाग्निरुद्रसुतकालनियामकत्वं कालानुकूलफलदोऽसि कलामयोऽसि। कल्याणकारक कलाधर शेखरोऽसि श्रीवल्लभेश भगवन् तव सुप्रभातम्। उग्रस्वरूप रिपुनाशक उग्रपुत्र सौम्योऽसि सोमविनुतोऽसि प्रशान्तरूप। सर्वेश सर्वफलकारक सर्वमूर्ते श्रीवल्लभेश भगवन् तव सुप्रभातम्। दारिद्र्यदुःखभयभञ्जन दक्ष स्वामिन् तारुण्यविग्रह धनादिफलप्रदायिन्। लावण्यमञ्जुलकलान्वितरञ्जितास्य हे विघ्ननाथ भगवन् तव सुप्रभातम्। गम्भीजतुष्टगणराजगकारपूज्य गान्धर्वगानपरिवर्तितनादमूर्ते। गाङ्गेयगण्यगणिताधिककलास्वरूप श्रीमद्विनायक विभो तव सुप्रभातम्। मूलादिचक्रनिलयोच्युतयोगमूर्ते त्वामादिदेवमनुचिन्त्य तरन्ति भक्ताः। रागादिदोषपरिहारकवेदवेद्या हे विघ्ननाथ भगवन् तव सुप्रभातम्। लक्ष्म्यादिशक्तियुतशक्तिगणेश्वरोऽसि दिव्याक्षरोऽसि शुभमन्त्रविराजितोऽसि। तन्त्रादिभिर्नुतनतेष्टतवल्लभेश हे विघ्ननाथ भगवन् तव सुप्रभातम्। नागोपवीतधरनाथ विनोदचित्त नागास्य नाशित महाघनतानुरक्त। आनन्दतुन्दिलतनो बहिरान्तरस्थ हे विघ्ननाथ भगवन् तव सुप्रभातम्। भद्रे भवक्त्र नवभद्रदभद्रतेज रुद्रप्रियात्मज मदद्रवशक्तियुक्त। आद्रिशजा मधुरवत्सलतानिधान हे विघ्ननाथ भगवन् तव सुप्रभातम्। सर्वार्थसिद्धिफलदायक बुद्धिदायिन् विघ्नात्रिवज्रपरिपूज्य चतुर्थिकाले। भद्रं पदं दिशसि भक्तगणार्थितोऽसि हे विघ्ननाथ भगवन् तव सुप्रभातम्। बालादिभव्य बहुरूपधरोऽसि देव चिन्तामणिस्त्वमसि सर्वफलप्रदोऽसि। त्वन्नाम दिव्यमणिरस्ति जगद्धिताय हे विघ्ननाथ भगवन् तव सुप्रभातम्। पार्वती प्रियपुत्राय पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ गजराजास्य कर्तव्यं लोकपालनम्। उत्तिष्ठोत्तिष्ठ विघ्नेश उत्तिष्ठ गणनायका। उत्तिष्ठ गिरिजापुत्रा जगतां मङ्गलं कुरु। श्रीकाणिपाकवरसिद्धिविनायकत्वं प्रीत्याद्य जागृहि कुरु प्रियमङ्गलानि। त्रैलोक्यरक्षणकराणि महोज्ज्वलानि श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीमद्विहारपुरवास शिवात्मजाता कूपोद्भवाद्भुतविलास स्वयंभूमूर्ते। श्रीदेवशङ्खलिखिताश्रितपादपद्मा श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीनारिकेळवनशोभितपुष्टिगात्रा क्षीराभिषिक्तशुभविग्रहतत्त्वमूर्ते। दिव्याङ्गमूषिकसुवाहनमोदरूपा श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीकाणिपाकवरभूतलवासतुष्ट हे आदिपूज्य अरुणारुणभानुतेज। प्राचीदिशाम्बरमिदं रविकान्तिनिष्ठं श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीबाहुदा शुभतरङ्गसुबाहुदत्त सुस्निग्धशीतलकणानपि सङ्गृहीत्य प्राभातवायुरिहयास्यति सेवनाय श्रीमद्विनायक विभो तव सुप्रभातम्। गौरीकराम्बुजसुलालितदिव्यवक्त्र श्रीकण्ठमानसमुदाकरमोदरूप। कैलासशैलशिखरस्थितबालभानो श्रीमद्गणेश्वर विभो तव सुप्रभातम्। दूर्वाङ्कुराणि जलजानि सुपुष्पकाणि बिल्वानि पूजनविधौ च सुसज्जितानि नित्यार्चनोत्सुकमदोत्कटवारणास्य श्रीमद्गणेश्वर विभो तव सुप्रभातम्। हृत्कूपमध्यसमुपस्थितचित्स्वरूप कूटस्थतत्त्वमिदमेव हि बोधनेन त्वामत्र भासि विदधासि समस्तशोभान् श्रीमद्गणेश्वर विभो तव सुप्रभातम्। श्रीमुद्गलाख्यमुनिसन्नुत सच्चरित्र वासिष्ठकृत्समदमुख्यऋषीश्वरीट्या वेदोक्तदेवगणमन्त्रगणादिनाथ श्रीमद्गणेश्वर विभो तव सुप्रभातम्। ऋग्वेदकीर्तितगणाधिपज्येष्ठराज त्वं ब्रह्मणस्पतिरिति प्रकटीकृतोऽसि आधर्वशीर्षमनुमन्त्रितदिव्यमूर्ते श्रीमद्गणेश्वर विभो तव सुप्रभातम्। ब्रह्मादिदेव परिकीर्तितवेदपाठाः त्वच्छूर्पकर्णकुहरौ प्रविशन्ति देवाः श्रुत्याधुनैव परिपालय धर्मसङ्घान् श्रीवल्लभेश भगवन् तव सुप्रभातम्। हेरम्बलम्बजठराद्भुतदिव्यगात्रा प्रारम्भपूजनमिदं दयया गृहीत्वा सर्वाशुभानि परिनाशय सर्वपुत्र श्रीवल्लभेश भगवन् तव सुप्रभातम्। भानुदयेन न हि दृश्यति चन्द्रबिम्बं त्वत्फालदेशशशिरेव विभाति नित्यं सत्यस्वरूपनिगमागमसन्नुताङ्घ्रे श्रीवल्लभेश भगवन् तव सुप्रभातम्। कालाग्निरुद्रसुतकालनियामकत्वं कालानुकूलफलदोऽसि कलामयोऽसि कल्याणकारककलाधरशेखरोऽसि श्रीवल्लभेश भगवन् तव सुप्रभातम्। उग्रस्वरूपरिपुनाशक उग्रपुत्र सौम्योऽसि सोमविनुतोऽसि प्रशान्तरूप सर्वेश सर्वफलकारक सर्वमूर्ते श्रीवल्लभेश भगवन् तव सुप्रभातम्। दारिद्र्यदुःखभयभञ्जनदक्षस्वामिन् तारुण्यविग्रहधनादिफलप्रदायिन् लावण्यमञ्जुलकलान्वितरञ्जितास्य हे विघ्ननाथ भगवन् तव सुप्रभातम्। गम्भीजतुष्टगणराजगकारपूज्य गान्धर्वगानपरिवर्तितनादमूर्ते गाङ्गेयगण्यगणिताधिककलास्वरूप श्रीमद्विनायक विभो तव सुप्रभातम्। मूलादिचक्रनिलयोच्युतयोगमूर्ते त्वामादिदेवमनुचिन्त्य तरन्ति भक्ताः रागादिदोषपरिहारकवेदवेद्या हे विघ्ननाथ भगवन् तव सुप्रभातम्। लक्ष्म्यादिशक्तियुतशक्तिगणेश्वरोऽसि दिव्याक्षरोऽसि शुभमन्त्रविराजितोऽसि तन्त्रादिभिर्नुतनतेष्टतवल्लभेश हे विघ्ननाथ भगवन् तव सुप्रभातम्। नागोपवीतधरनाथ विनोदचित्त नागास्य नाशितमहाघनतानुरक्त आनन्दतुन्दिलतनो बहिरान्तरस्थ हे विघ्ननाथ भगवन् तव सुप्रभातम्। भद्रे भवक्त्र नवभद्रदभद्रतेज रुद्रप्रियात्मज मदद्रवशक्तियुक्त आद्रीशजा मधुरवत्सलतानिधान हे विघ्ननाथ भगवन् तव सुप्रभातम्। सर्वार्थसिद्धिफलदायक बुद्धिदायिन् विघ्नात्रिवज्रपरिपूज्य चतुर्थिकाले भद्रं पदं दिशसि भक्तगणार्थितोऽसि हे विघ्ननाथ भगवन् तव सुप्रभातम्। बालादिभव्य बहुरूपधरोऽसि देव चिन्तामणिस्त्वमसि सर्वफलप्रदोऽसि त्वन्नाम दिव्यमणिरस्ति जगद्धिताय हे विघ्ननाथ भगवन् तव सुप्रभातम्। पार्वती प्रियपुत्राय पूर्वा सन्ध्या प्रवर्तते उत्तिष्ठ गजराजास्य कर्तव्यं लोकपालनम्। उत्तिष्ठोत्तिष्ठ विघ्नेश उत्तिष्ठ गणनायका। उत्तिष्ठ गिरिजापुत्रा जगतां मङ्गलं कुरु। श्रीकाणिपाकवरसिद्धिविनायकत्वं प्रीत्याद्य जागृहि कुरु प्रियमङ्गलानि। त्रैलोक्यरक्षणकराणि महोज्ज्वलानि श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीमद्विहारपुरवास शिवात्मजाता कूपोद्भवाद्भुतविलास स्वयम्भुमूर्ते। श्रीदेवशङ्खलिखिताश्रितपादपद्मा श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीनारिकेळवनशोभितपुष्टिगात्रा क्षीराभिषिक्तशुभविग्रहतत्त्वमूर्ते। दिव्याङ्गमूषिकसुवाहनमोदरूपा श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीकाणिपाकवरभूतलवासतुष्ट हे आदिपूज्य अरुणारुणभानुतेज। प्राचीदिशाम्बरमिदं रविकान्तिनिष्ठं श्रीमद्विनायक विभो तव सुप्रभातम्। श्रीबाहुदा शुभतरङ्गसुबाहुदत्त सुस्निग्धशीतलकणानपि सङ्गृहीत्य प्राभातवायुरिहयास्यति सेवनाय श्रीमद्विनायक विभो तव सुप्रभातम्। गौरीकराम्बुजसुलालितदिव्यवक्त्र श्रीकण्ठमानसमुदाकरमोदरूप। कैलासशैलशिखरस्थितबालभानो श्रीमद्गणेश्वर विभो तव सुप्रभातम्। दूर्वाङ्कुराणि जलजानि सुपुष्पकाणि बिल्वानि पूजनविधौ च सुसज्जितानि। नित्यार्चनोत्सुकमदोत्कटवारणास्य श्रीमद्गणेश्वर विभो तव सुप्रभातम्। हृत्कूपमध्यसमुपस्थितचित्स्वरूप कूटस्थतत्त्वमिदमेव हि बोधनेन त्वामत्र भासि विदधासि समस्तशोभान् श्रीमद्गणेश्वर विभो तव सुप्रभातम्। श्रीमुद्गलाख्यमुनिसन्नुत सच्चरित्र वासिष्ठगृत्समदमुख्य ऋषीश्वरीट्या वेदोक्तदेवगणमन्त्रगणादिनाथ श्रीमद्गणेश्वर विभो तव सुप्रभातम्। ऋग्वेदकीर्तितगणाधिपज्येष्ठराजा त्वं ब्रह्मणस्पतिरिति प्रकटीकृतोऽसि। आधर्वशीर्षमनुमन्त्रितदिव्यमूर्ते श्रीमद्गणेश्वर विभो तव सुप्रभातम्। ब्रह्मादिदेव परिकीर्तितवेदपाठाः त्वच्छूर्पकर्णकुहरौ प्रविशन्ति देवाः। श्रुत्याधुनैव परिपालय धर्मसङ्घान् श्रीवल्लभेश भगवन् तव सुप्रभातम्। हेरम्बलम्बजठराद्भुतदिव्यगात्रा प्रारम्भपूजनमिदं दयया गृहीत्वा सर्वाशुभानि परिनाशय सर्वपुत्र श्रीवल्लभेश भगवन् तव सुप्रभातम्। भानुदयेन न हि दृश्यति चन्द्रबिम्बं त्वत्फालदेशशशिरेव विभाति नित्यं। सत्यस्वरूपनिगमागमसन्नुताङ्घ्रे श्रीवल्लभेश भगवन् तव सुप्रभातम्। कालाग्निरुद्रसुतकालनियामकत्वं कालानुकूलफलदोऽसि कलामयोऽसि। कल्याणकारककलाधरशेखरोऽसि श्रीवल्लभेश भगवन् तव सुप्रभातम्। उग्रस्वरूपरिपुनाशक उग्रपुत्र सौम्योऽसि सोमविनुतोऽसि प्रशान्तरूप। सर्वेश सर्वफलकारक सर्वमूर्ते श्रीवल्लभेश भगवन् तव सुप्रभातम्। दारिद्र्यदुःखभयभञ्जन दक्ष स्वामिन् तारुण्यविग्रहधनादिफलप्रदायिन्। लावण्यमञ्जुलकलान्वितरञ्जितास्य हे विघ्ननाथ भगवन् तव सुप्रभातम्। गम्भीजतुष्टगणराजगकारपूज्य गान्धर्वगानपरिवर्तितनादमूर्ते। गाङ्गेयगण्यगणिताधिककलास्वरूप श्रीमद्विनायक विभो तव सुप्रभातम्। मूलादिचक्रनिलयोच्युतयोगमूर्ते त्वामादिदेवमनुचिन्त्य तरन्ति भक्ताः। रागादिदोषपरिहारकवेदवेद्या हे विघ्ननाथ भगवन् तव सुप्रभातम्। लक्ष्म्यादिशक्तियुतशक्ति गणेश्वरोऽसि दिव्याक्षरोऽसि शुभमन्त्रविराजितोऽसि तन्त्रादिभिर्नुत।